प्रिय प्रेक्षकाः श्रोतारश्च सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। प्रधानवार्ताः। अनन्तपुर्याः मेट्रो रैल्यान विषये समग्र पुरोगतिः आविष्करोतीति वित्तमन्त्री। रेल्वे मन्त्रालयः स्वरैल् इति नूतन कम्प्यूटर् आप् विकासयति। वार्ताः सविस्तरम्। रेल्वे मन्त्रालयः नूतन कम्प्यूटर् आप् स्वरैल्वे निर्माति। अतः रेल्वे यात्रिकाणां सर्वाण्यपि समग्र सेवनानि एकस्मिन् आप् उपायेन लभते इति सौकर्यमस्ति। अनन्तपुर्याः समग्र पुरोगतेः आविर्भावार्थं मेट्रो रैल् यानस्य प्रारम्भप्रवर्तनानि अस्मिन् वर्षे एव प्रारभते इति वित्तमन्त्री श्री बालगोपालः प्रस्तावयामास। टेक्नो पार्क् समीपदेशात् कळक्कूटदेशात् आरभ्य किഴക്കേക്കോട്ട देशं यावत् 240 किलोमीटर् रैल् सम्बन्धः एव परिगणना विषये अस्ति इति सः प्रास्तौत्। कुक्कुटपरदेशे अपि मेट्रो रैल् यानस्य प्रारम्भ प्रवर्धन पद्धतिरस्ति इति सः प्रस्तावयति स्म। धन्यवादः।